ओम श्री चिन्मय सद्गुरवे नमः। समस्त जन कल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरम्। हरि ओम। भवतः सर्वेषां चरणे वन्दिता अस्मि। भारतस्य प्रतिष्ठेत्वे संस्कृतं संस्कृतिस्तथा। अद्य राष्ट्रीय संस्कृतदिनम्। अतः इदानीं वयं सर्वे किञ्चित् संस्कृतामृतम् आस्वादयामः। अस्य शुभसायाह्नस्य आरम्भः प्रार्थनया करिष्यामः। ब्रह्मचारिणी गीता एवं ब्रह्मचारिणी दिव्यवदनी कलकूजितकण्ठेन ईश्वरस्य अनुग्रह आवाहयिष्यति।
संस्कृतभाषा नैव क्लिष्टा न च कठिना। अधुना अस्माकं मित्रं नरसिंहः संस्कृतभाषायाः वैशिष्ट्यं प्रकटीकरोति। संस्कृतभाषा दिनावसरे पूज्य आचार्यवर्य मानित सन्यासिन्याः सर्वान् सभासद्याः अभिनन्दनपूर्वक नमस्कारं करोमि। भाषा का भाषते अनया भाषा। सर्वे प्रजाः भावप्रकटनं तदा कोऽपि व्यवहारं यस्मिन् क्रियते सा भाषा। भाषा विना कोऽपि मन्तुमपि न शक्नोति। विश्वेस्मिन् सर्वासु भाषासु मध्ये संस्कृतभाषा मकुटायमाना भवति। भाषासु मुख्या मधुरा दिव्या गीर्वाणभारती। सर्वासु विद्यमानासु भाषासु संस्कृतम् अत्यन्त प्राचीना भाषा। आदिकवि वाल्मीकिना विरचितं रामायणम् आधुनिकविदुषाः क्रीस्तुपूर्व 5మ शताब्दे ग्रन्थ इति मन्यन्ते। तस्मात् अपि पूर्वे अलिखितम् अपौरुषेयम् अपरिमित वेदवाङ्मयं सन्ति, अनादिकालात् सन्ति। अस्याः भाषायाः व्याकरणमपि बहुपटिष्ठं विश्वविख्यातं देशदेशान्तर बुधजनकीर्तितं च भवति। बहूनि महर्षिभिः संस्कृतव्याकरणं रचयांश्चक्रुः। तेषु 3 महर्षयः अत्यन्तप्रख्याताः। ते मुनित्रयनाम्ना ज्ञायन्ते। भाष्यकारं पतञ्जलिं, वृत्तिकारं वररुचिं, पाणिनिं सूत्रकारं च सदा वन्दे मुनित्रयम्। क्रीस्तुपूर्व 4th शताब्दे महर्षिणा पाणिनिना विरचित अष्टाध्याय्यां प्रयोगितनियमेषु आधुनिकसङ्गणकशास्त्रे प्रयोगित 22वासी बेकस्नौर् महोदयाभ्यां विरचित बेकस्नौर् फार्म् नाम विख्यातनियमेषु अतीव सामीप्यमस्ति। तस्मात् कारणात् केचित् विद्वांसाः तं पाणिनि बेकस् फार्म् नाम्ना स्मर्यन्ते। न केवल हैन्दवः परन्तु मैत्रेयरक्षितः, शाकटायनः, भद्रेश्वरशूरी, हेमचन्द्रशूरी इत्याद्याः जैनाः बौद्धाश्च व्याकरणशास्त्रे बहुमुखप्रज्ञा प्रदर्शितवन्तः, अनेकग्रन्थाः रचितवन्तश्च। केवल व्याकरणमेव न, भाषा सौन्दर्यविषये अपि संस्कृतं निरुपमानं भवति। अस्यां भाषायां पद्य, गद्य, चम्पू, नाटक, काव्य, लघुकाव्य, महाकाव्य, पुराण, इतिहास, सूत्र, भाष्य, टिप्पणी, टीका इत्यादि अनेकाः ग्रन्थाः सन्ति, अनेकाः विधाः ग्रन्थाः सन्ति। वेदव्यासमहर्षिणा कृत पुराण इतिहासाः, तत्त्वविचारणीयानि आस्तिकनास्तिकदर्शनशास्त्राणि, कालिदासभारव्यादेः कृतानि मानसोल्लासनानि अनेक नवरसभरितकाव्यानि, जनजीवननित्योपकृतानि मनुधर्म आयुर्वेदशास्त्राणि अनेकशास्त्राणि संस्कृतमात्रं बहुधा शोभयन्ति। आधुनिककाले अपि रामविजयं, रामचन्द्रलघुकाव्यसङ्ग्रहः, प्रसन्नाञ्जनेयं, शिवरामाभिविजयम् इत्यादिना बहवः ग्रन्थाः अस्यां भाषायां रघुनाथाचार्यः, पुलेरश्रीरामचन्द्रः, अर्कसोमयाजी इत्यादि महान् विद्वांसेभ्यः लिख्यन्ते। मैक्स मुलर, मोनियर विलियम्स, विलियम विट्ने, कोल्ब्रेक इत्यादि पाश्चात्याः अपि जर्मनी, इंग्लैंड, फ्रांस, अमेरिका देशस्थाः बहुभाषा कोविदाः अपि संस्कृतभाषायां बहु परिशोधितवन्तः, परिश्रामितवन्तः, श्लाघितवन्तश्च। संस्कृताध्ययनेन विना न कोऽपि सद्भारतीयः वा सद्विद्वान् वा भवितुं शक्नोति इति महात्मा गान्धी अवदत्। विश्वेस्मिन् संस्कृतभाषा अत्युत्तमभाषा इति मैक्स मुलर महोदयः अपि उक्तवन्तः। अत्यन्तवैभवोपेता अपि अधुना संस्कृतभाषां सामान्यजनबाहुल्ये निराधरणम् अभवत्। तां गीर्वाणीं कष्टतरां केवल बुधजनवाणीं मन्यन्ते। केचित् नास्तिकमतावलम्बिनः साम्यवाद समाजवादाख्याः संस्कृतभाषायाम् अकारणं द्विषन्ति। भाषा केवलं भावनायाः प्रकटनसाधनं। भावनेभ्यः सा आकाशवत् अलिप्ता। यदि काभिः अभिप्रायाणि सिद्धान्तानि अस्वीकृतानि चेत् तान् खण्डयतु अथवा खण्डयित्वा ग्रन्थान् लिखन्तु। परन्तु अलिप्तायाः भाषायाः उपरि द्वेषम् अर्थरहितम् अनर्थदायकं च। बौद्धजैनाः, चार्वाकादि नास्तिकाः, वेदनिन्दकाः अपि संस्कृतभाषायां प्रेम, आदरं, भक्ति अदर्शयन्। ते तेषाम् अभिप्रायाणि वादप्रतिवादनानि अपि अघोषयत्।
संस्कृतभाषायाः संस्कृतेः अविनाभावसम्बन्धः अस्ति। यदि तं निराकरोति चेत् चरित्रहीनाः भविष्यन्ति। कापि भाषा जनजीवनस्रवन्त्याम् अस्ति चेत् तस्याः सौरभं दशदिशासु वर्धते। तदर्थं भारतप्रभुत्वं संस्कृतभाषाोद्धरणाय आंध्र, बिहार, देहली, केरला, महाराष्ट्र, ओडिस्सा, राजस्थान, उत्तर प्रदेश, गुजरात, उत्तराखंड, मध्य प्रदेश, कर्नाटक इत्यादि राष्ट्रेषु संस्कृत विश्वविद्यालयानि स्थापयति। भारतीय विद्याभवनं, संस्कृत भारती, संस्कृत भाषा प्रचार समिति इत्यादि व्यवस्थाः संस्कृत भाषा विकासाय गुरुपरिश्रमं कुर्वन्ति। अनेकाः अज्ञातपण्डितवर्याः अपि तस्याः प्रतिफलापेक्षरहितं सेवन्ते। कर्नाटकराष्ट्रे मट्टूरु, होशवल्ली नाम द्वे ग्रामयोः, मध्यप्रदेशराष्ट्रे जिह्री, मोहद, बधुवर नाम्न त्रीणि ग्रामेषु अधुना सर्वे जनाः प्रतिदिनं परस्परं सर्वव्यवहारं संस्कृतभाषायां व्यवह्रियन्ते इति अहं शृणोमि। इति मोदनीयविषयः। केवलं शुद्धा भाषा पुरुषं भूषयति इति भवान् सर्वे ज्ञातवन्तः। तस्मात् इदानीं वयं सर्वे संस्कृतभाषा अध्ययन, अध्यापन, पठन, पाठन, संभाषणद्वारा अस्मान् भूषयामः, संस्कृतिम् उद्धारयामः च। हरि ओम्। अधुना हास्यवेला। एकस्मिन् गृहे किञ्चित् चौरम् अभवत्। पश्यतु। उत्तिष्ठतु। केचन चौराः अस्मत् गृहं प्रविष्टाः। मन्ये अधुना ते मया पक्वं हस्तनम् अन्नं खादन्तः सन्ति। अस्तु, तर्हि रुग्णवाहिकाम् आह्वयामि। रुग्णवाहिका मीन्स एम्बुलेंस। सर्वभाषा जनन्याः माहात्म्यं देशविदेशेषु प्रसिद्धम्। आपादमधुरसङ्गीतेन अस्माकं गानगन्धर्वाः तस्य माहात्म्यं कीर्तयिष्यन्ति अधुना। अमृतवाणी संस्कृत भाषा दैव कृष्णान जगदिना, दैव कृष्णान जगदिना। कवि कोकिल वाल्मीकि विरचिता रामायण रमणीय कथा, अतीव सरला मधुर मंजुला, दैव कृष्णान जगदिना, दैव कृष्णान जगदिना। व्यास विरचिता गणेश लिखिता महाभारते पुण्यकथा, कौरव पाण्डव संकर मथिता, दैव कृष्णान जगदिना, दैव कृष्णान जगदिना। कुरुक्षेत्र समराङ्गण गीता, विश्ववन्दिता भगवद्गीता, अमृत मधुरा कल्पदीपिका, दैव कृष्णान जगदिना, दैव कृष्णान जगदिना। कविकुल गुरु नवरसोन्मीक्षता, ऋतुरघुकुमार कविता, विक्रम शाकुन्तल मालविका, दैव कृष्णान जगदिना, दैव कृष्णान जगदिना। ललिता हृदया रमणीया, अमृतवाणी संस्कृत भाषा दैव कृष्णान जगदिना, दैव कृष्णान जगदिना। दैव कृष्णान जगदिना, दैव कृष्णान जगदिना, जगदिना, जगदिना।
अस्य वेदान्तशिबिरस्य सम्पत्तिः खलु अस्माकं प्रौढाः। अधुना ते अस्मत्समीक्षे एकं वेदान्तविषये नाटकं प्रदर्शयन्ति। विभूषयन्ति पुरुषं हारान चन्द्रोज्ज्वला न स्नानं न विलेपनं न कुसुमं नालङ्कृता मूर्धजा वाण्येका समलं करोति पुरुषं या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततं वाग्भूषणं भूषणं वाग्भूषणं भूषणम्। चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशयाः। वेदांत सिद्धान्ते मां कोऽपि सन्देहः नास्ति, किन्तु मायाम् अहम् अवगन्तुं न शक्नोमि। अहमपि शङ्के सन्नाप्यसन्नापि। श्रुतिमाते वद। सन्नाप्यसन्नाप्युभयात्मिकानो भिन्नाप्यभिन्नाप्युभयात्मिकानो साङ्गाप्यनङ्गायुभयात्मिकानो महाद्भुता निर्वचनीय रूपा। अनिर्वचनीय रूपा माया भावरूपा अभावरूपा वा? माया विषये मा चिन्तय। आम्, वेदांत तात्पर्य निर्णये मननं कुरु। भो भो एकां वार्तां शृणु। अस्माकं ग्रामे एकः मायावी आगतः। तस्य नाम ऐन्द्रजालिकः। तं वयम् आह्वयामः किम्? माया विषये सः उत्तमविद्वान् अस्ति। मम भार्या जानाति सकलां ग्रामवार्ताम्। अये अत्र आगच्छतु, अत्रैव किञ्चित् कार्यम् अस्ति। किम् इति पदे पदे आह्वयति भवान्? तं मायाविनम् अत्र आगन्तुं सूचयतु। स्वामी पश्य, मायावी अत्र एव आगतः। तेन सह ऐन्द्रजालिकस्य सहकारिणी, तस्याः नाम सम्मोहिनी। नमस्कारः। आगच्छतु आगच्छतु, युक्ते समये आगतवान्। कृपया उपविशतु। नमस्कारः। अहं शृणोमि यूयं सर्वे वेदांत पंडित प्रकाण्डाः। न, वयं वेदान्त छात्राः। अस्माकम् आचार्यः अतिश्रेष्ठ वेदान्ती अस्ति। सः अस्मान् मौनेन उपदिशति। मौनेन? सम्मोहिनी श्रुतवती किम्? तेषाम् आचार्य मौनेन उपदिशति। हे विद्वांसः, भारतवर्षे ऐन्द्रजालिकस्य समः विद्वान् श्रेष्ठः कोऽपि नास्ति। भवन्तः सर्वे ऐन्द्रजालिकस्य शिष्या भवन्तु। न न, कदापि न। वयम् अस्माकं गुरोः पादौ न त्यजामः। भवन्तः सर्वे अस्मिन् विषये पुनरपि एकवारं चिन्तयन्तु। एषः सुवर्ण अवसरः पुनः न लभते। न न, कदापि न। सम्मोहिनी वदतु, तान् कं पाठं पाठयामि? एषः मम प्रथमपाठः। पुत्र एव आत्मा। अहं सुस्पष्टं जानामि, पुत्रः एव आत्मा अस्ति। पुत्रे पुष्टे नष्टे च अहमेव पुष्ट
नष्टः च अङ्गादङ्गात् सम्भवसि हृदयादभिजायसि आत्मा वै पुत्र नामासि सजीव शरदशतम्। भवती ऐन्द्रजालिकस्य वशं न आगच्छति। ऐन्द्रजालिकः महान् अस्ति, सत्यं वदति। पुत्रः एव आत्मा अस्ति। अहं युक्तितः सिद्धं करोमि। स्वस्मिन्नेव पुत्रे अपि प्रेमदर्शनात्। श्रुतिमाते साहाय्यं कुरु। छायाश्रुति छायाश्रुति छायाश्रुते वदतु वदतु शीघ्रं वदतु। आत्मा वै पुत्र उत्पन्न इति वेदानुशासनम् तस्मादस्य भवेत् वक्ता आयुरिन्द्रियसत्त्ववान्। श्रुतिमाते अतिशीघ्रं साहाय्यं कुरु। हे पुत्र भज गोविंदम। काते कांता कस्ते पुत्रः संसारोऽयमतीव विचित्रः। कस्य त्वं कः कुत आयातः तत्त्वं चिन्तय तदिह भ्रातः। गुरुदेव त्वं करुणासिन्धुः अस्मि। हे दुष्ट अहं त्वां दण्डयामि। एषः मम द्वितीयः पाठः। देह आत्मा अहं सुस्पष्टं जानामि। देह एव आत्मा अस्ति। दृढं कृत्वा धृतं भवेत्। भस्मीभूतस्य देहस्य पुनरागमनं कुतः? मम देह आत्मा। छायासुते प्रमाणं दद। स वा एष पुरुषोन्नरसमयः तस्येदमेव शिरः। अयं दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदं बुद्धं प्रतिष्ठा। देहः एव आत्मा अस्ति चेत् किं भो मम देहः एवं वदसि? मदीयत्वेन ज्ञातम् आत्मा न भवति। न जानासि वा? श्रुतिमाते साहाय्यं कुरु। अत्रात्मबुद्धिं त्यज मूढबुद्धे त्वं मा समेदोऽस्ति पुरीशराशौ। सर्वात्मनि ब्रह्मणि निर्विकल्पे कुरुष्व शान्तिं परमां भजस्व। गुरुदेव मन आत्मा बुद्धि आत्मा शुद्धम आत्मा। आत्मा सिद्धशीलोपरि तिष्ठति आलोक आकाशे भ्रमति। आत्मा स्थूल सूक्ष्म कारण शरीरात् व्यतिरिक्तः देहान्तरक्षमः कर्ता भोक्ता जीवः न ईश्वरः फलदाता। कर्म एव स्वयं फलदाता। आत्मा पुरुषः आत्मा ज्ञानालम्बनः आत्मा असंगः आत्मा भोक्ता किंतु न कर्ता। आम आत्मा न कर्ता प्रकृति एव कर्त्री। आत्मा भोक्ता एव। श्रुतिमाते शीघ्रं साहाय्यं कुरु। स्वामी ऐन्द्रजालिकस्य वशं न आगच्छेत्। प्रकृति विकृति शून्यं भावनातीत भावं
समरसमसमानं मानसम्बन्धदूरं निगमवचनसिद्धं नित्यमस्मत्प्रसिद्धं हृदि कलयति विद्वान् ब्रह्मपूर्णं समाधौ। अद्वैतमेव सत्यम्। मम नाम अखंडाकारवृत्ति। अहम् अविद्यां नाशितवती। न गुरुभक्ताः प्रणश्यन्ति न गुरुभक्ताः प्रणश्यन्ति। अज्ञानकलुषं जीवं ज्ञानाभ्यासाद् विनिर्मलं कृत्वा ज्ञानं स्वयं नश्येत् जलं कतकरेणुवत्। अम्ब अद्य मया शिक्षकः मम मित्रस्य कुचेष्टितात् रक्षितः। साधु वत्स, किं कृतं त्वया? मम मित्रः शिक्षकस्य आसने एकं कीलं स्थापितवान् आसीत्। यदा स शिक्षकः आसने उपवेष्टुमेव आगतः तदा तत् आसनमेव अहं निष्कासितवान्। संस्कृत भाषा जाति मत वर्ण व्यवस्था अधीता। यूसुफ अली केचेरी एकः केरलीय मोहम्मदीयः। अधुना तेन कृतम् एकं गीतं शृण्मः। प्रियामैनी राहुल पाठक। जानकी जाने रामा जानकी जाने कदन निधानं नाहं जाने मोक्षदहानं नाहं जाने जानकी जाने रामा विषादकाले सदा त्वमेव मयान्तकाले प्रभा त्वमेव विषादकाले सदा त्वमेव मयान्तकाले प्रभा त्वमेव भवापि नौका त्वमेव देवा भवापि नौका त्वमेव देवा भजे भवन्तं रमाभिरामा भजे भवन्तं रमाभिरामा जानकी
श्रीमती प्रिया त्यागराजन् एकम् उपन्यासं सादरीकर्तुम् इच्छति। प्रिया, आगच्छन्तु। ओम श्री चिन्मय सद्गुरवे नमः। हरि ओम। सर्व स्वामी स्वामिनी गणान्, सर्व सहछात्रान् तथा अन्य प्रेक्षकान् च अभिवाद्य अहं भवतः समक्षे अस्मिन् शुभदिनस्य मङ्गलावसरे दिव्य संस्कृत भाषया श्री सद्गुरु महिमा इति अतिकठिनविषये मम विचारप्रदर्शनं कर्तुम् इच्छामि। त्रुटयः क्षम्यन्ताम्। केचिदपि क्षेत्रे सफलतां प्रापणाय श्री सद्गुरोः अनुग्रहम् आवश्यकमेव। भगवान् अपि श्री कृष्ण अवतार समये सान्दीपनि ऋषेः गुरुकुलं गत्वा गुरुं सेवितवान्, सकल विद्याम् अधीतवान् च। अस्माकं जीवने अपि श्री गुरोः कृपा अत्यावश्यका इति निर्दिश्य एकां कथां शृण्मः। पुरा बलरामो नाम एकः बालकः आसीत्। तस्य नाम्नि एव बलम् अवर्तत। सः तत्त्वतः बलहीनः एव। अकस्मात् दैवात् तस्य वामहस्तः विनष्टः। विद्यालये सर्वे बालकाः तं सदा अपीडयन्। अहं येन केन प्रकारेण बलं प्राप्य हस्तं ऋते अपि किमपि महत् कार्यं साधयामि इति मनसि निश्चितवान्। तस्मिन् कराटे विद्यां शिक्षितुम् इच्छा अभवत्। परन्तु तस्य विनष्टं हस्तं दृष्ट्वा कोऽपि आचार्यः तं न स्वीकरोत्। दुःखार्तितं विषीदन्तं तं बालं दृष्ट्वा कश्चन वृद्धः परया कृपया तम् आह्वयत्। बाल, मा शुच, अहं त्वां पाठयामि। त्वं सम्यक् शिक्षितुम् अर्हसि, परन्तु मम अनुशासनं यथावत् अनुवर्तनीयमेव इति अब्रवीत्। बालः हर्षितः अभवत्। प्रथमे दिने आचार्यः बालं वातायनानि प्रक्षालितुम् आदिष्टवान्। द्वितीये दिने शालां मार्जयितुम् उपदिष्टवान्। तृतीये दिने भित्तौ रङ्गलेपनं कर्तुम् आदिष्टवान्। तदनन्तरं भूय एव प्रतिदिनं मार्जनादिक्रियां काचित् क्रियां दत्तवान् आचार्यः। बालः अपि सकलक्रियां तथा एव सम्यक् कृतवान्। इत्थं दिनानि, सप्ताहानि, मासानि अगच्छन्। षण्मासानन्तरम् आचार्यः बालम् आह्वयित्वा एकां कराटे प्रक्रियाम् अध्यापयत्। बालः अपि उत्साहेन पठितवान्, अभ्यासमपि कृतवान्। परन्तु बहुदिनान्तरमपि एकामेव प्रक्रियाम् अध्यापयितवान् आचार्यः। एकवर्षानन्तरम् आचार्यः पुनः बालम् आह्वयित्वा अवदत्, एका राष्ट्रीयकराटे स्पर्धा वर्तते, त्वं तस्मिन् सहभागं कुरु इति। विस्मितवान् बालः, अहं सहभागः भवितुं न शक्नोमि। एकामेव प्रक्रियां जानामि, कथं जयिष्यामि? सहभागं करोमि चेत् मरणमेव प्राप्नोमि इति अविलापयत्। तदा आचार्यः, त्वया शक्यते, त्वया करणीयमेव इति उक्तवान्। बालः अपि स्पर्धायां सहभागं कृतवान्। अग्रिमस्पर्धाः सुलभेन एव जितवान्। अन्यानां कृपया एव अहं जितवान् इति चिन्तितवान् बालकः। उत्तरा
कठिनापि स्पर्धाः बालकः किञ्चित् श्रमेण जितवान्। चरमस्पर्धायाम् अन्यपुष्टः प्रतिस्पर्धिनं दृष्ट्वा भीतः सः आचार्यम् उपगम्य न योत्स्य इति उक्त्वा तूष्णीम् अतिष्ठत्। तदा आचार्यः त्वया शक्यते, त्वया करणीयमेव इति प्रोत्साहितवान्। अहो आश्चर्यम्, अन्तिमस्पर्धा अपि बालः एव जितवान्। विस्मितवान् बालः आचार्यम् अपृच्छत्, अहम् एकहस्तः एकां प्रक्रियामेव जानामि, कथं तर्हि एतद् महत् कठिनां स्पर्धां जितवान् इति। तदा आचार्य अब्रवीत्, एतस्यां कराटे प्रक्रियायां केवलम् एकमेव प्रत्युत्तरं वर्तते, परन्तु एतत् प्रत्युत्तरं प्रतिस्पर्धिनेः वामहस्तं विना कोऽपि न कर्तुं शक्नोति। अतः तव नष्टेन वामहस्तेन एव जितवान् असि इति। अस्मिन् कथायामिव अस्माकं जीवने अपि श्रीगुरोः कृपा एव अस्माकं दोषाः गुणेषु प्रतिवर्तयति। भगवान् श्रीकृष्ण श्रीमद् भागवत पुराणे अनुमोदितः गुरोर् अनुग्रहेणैव पुमान् पूर्णः प्रशान्ते इति। सद्गुरोः कृपा सर्वेषां कृते सदा एव वर्तते। वयं सर्वे श्रीगुरोः कृपापात्राः सद् उपकरणानि च भवेयुः इति प्रार्थयामः। हरि ओम्। प्रिया, अतीव धन्यवादाः। संस्कृतभाषायां बहूनि साहित्यानि सन्ति। तस्मिन् मुक्तकानि अपि सन्ति। एकं मुक्तकं शृण्वः। एकदा पार्वती माता अस्माकं सर्वेषां कृते पाकं पचति स्म। केचन रोदन्ति स्म। सा शृण्मः, सा श्नोति, सा आगतवती, सा पृष्टवती, हे रम्ब, किमम्ब, रोदिषि कथं, कर्णौलुतत्यग्निभूः, किं ते स्कन्दविचेष्टितं, मम पुरा संख्या कृता चाक्षुषा, नैतत्तेऽप्युचितं गजास्य चरितं, न सामिमीते ममे, तावद् एव सहसा विलोक्य हसितव्यग्रा शिवा पातु वः। अधुना एका विनोदकणिका पश्यन्तु, तदनन्तरं कृपया हसन्तु। एतत् वस्त्रं निर्मातुं कति दिनानि अपेक्षते? तव नूतनं वस्त्रं निर्मातुं मासद्वयम् अपेक्षते। मासद्वयं? बृहन्तं लोकम् इमं निर्मातुं भगवान् एकमपि सप्ताहं न अपेक्षते। अतित्वरया निर्मितस्य लोकस्य अवस्थां भवान् एव पश्यतु। बहुजनप्रार्थनानुसारं पुनरेकवारं गन्धर्वान् आह्वयामि। मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुर भाषा। मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुर भाषा।
ऐमतस्तव पोषणक्षमता ऐमातस्तव पोषणक्षमता मम वचनातीता मम वचनातीता सुन्दर सुरभाषा सुन्दर सुरभाषा मुनिवर विलसित कविवर विकसित मंजुल मंजूषा वेद व्यास वाल्मीकि मुनीनां वेदव्यास वाल्मीकि मुनीनां कालिदास बाणादि कवीनां कालिदास बाणादि कवीनां पौराणिक सामान्य जनानां पौराणिक सामान्य जनानां जीवनस्य आशा जीवनस्य आशा सुन्दर सुरभाषा सुन्दर सुरभाषा मुनिवर विकसित कविवर विकसित मंजुल मंजूषा सुन्दर सुरभाषा श्रुति सुख निनदे सकल प्रमोदे श्रुति सुकन्नदे सकल प्रमोदे स्मृति हित वरदे सरस विनोदे वरदे सरस विनोदे गतिपति प्रेरक काव्य विशारदे गतिमति प्रेरक काव्य विशारदे तव संस्कृतिरेषा तव संस्कृतिरेषा सुन्दर सुरभाषा सुन्दर सुरभाषा मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुन्दर सुरभाषा नवरस रुचिरालङ्कृतिधारा नवरस रुचिरालङ्कृतिधारा वेद विषय वेदान्त विचारा वेद विषय वेदान्त विचारा वैरव्योम शास्त्रादि विहारा वैद्यव्योम शास्त्रादि विहारा विजयते धराया विजयते धराया सुन्दर सुरभाषा सुन्दर सुरभाषा मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुन्दर सुरभाषा मुनिवर विकसित कविवर विकसित मंजुल मंजूषा सुन्दर सुरभाषा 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 काव्येषु नाटकं रम्यम् इति प्रसिद्धम्। 15 वेदान्तशिबिरछात्राः सर्वकलाकोविदाः इति प्रथिताः। तैः अधुना एकं सुन्दरं नाटकं भवतः समक्षे नाटयन्ति। आगच्छन्तु, पश्यामः।
व्यास भगवतः अवतारदिनः संस्कृतस्य संस्कृते च संस्थापकम् पूज्यमानं बादरायणं गुरुपरम्परां च नमः। अखिललोकेषु संस्कृतदिनोत्सवः खलु अयं पञ्चदशदिनान्तशिबिरच्छात्राः अस्मिन् शुभदिने भवतां समक्षे एकं लघुनाटकं नटितुमिच्छामः। नाटकस्य नाम गुरुमहिमा इति। कथा वेदेतिहासप्रसिद्धा इति संचिन्त्य दयक्षम्यताम्। दुचरणेषु निष्कपटभक्ति भूयादिति अनुगृह्णन्तु तत्र भवन्तः। अरुणपुरग्रामे दरिद्रब्राह्मणस्य गृहः क्षुधार्ता बालकाः क्रीडन्तः प्रविशन्ति। वृक्षाग्रवासी न च पक्षिराजः त्रिनेत्रधारी न च शूलपाणिः त्वक्वस्त्रधारी न च सिद्धयोगी जलं च बिभ्रन्न घटो न मेघः। एषः कः? किं तत् खाद्यं वस्तु वा? भगिनी, प्रश्नस्य उत्तरः प्रश्नेन मा। अस्तु भ्रातः, वयं तु न ज्ञातुं शक्नुमः। नारिकेलम्। अस्तु, इदानीं द्वितीया प्रहेलिका शृणोतु। सहोदर, अहं क्षुधार्ता अस्मि। किञ्चित् जलं पिब भगिनी। पूर्वे अपि त्वं मां जलं पिब इति अब्रवीत्। इदानीं भाडमति बुभुक्षा मम। शुनश्चेप, नदीं गच्छ, एकं घटं जलम् आनय। माता माम् आह्वयति, गन्तव्यं मया। मातः, अहं बुभुक्षु अस्मि। द्विवारं मया जलं पीतं। किञ्चित् भोजनाय अपि ददातु। पिता आगमिष्यति अधुना। किञ्चित् प्रतीक्षां कुरु। सहधर्मिणी, अद्य गुरुपरिश्रमेणापि किञ्चिदपि न लब्धं। रिक्तहस्तः आगतोऽस्मि। आपणिकोऽपि ऋणेन अन्नं दातुं तिरस्कारं प्रकटितवान्। इत्थम् अब्रवीत् स दुष्टः। अनेकानि अपत्न्यानि खलु, किमपि विक्रीय धनमानय इति। भो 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 आर्याः, शृण्वन्तु शृण्वन्तु शृण्वन्तु। श्री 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 रविवंश तिलकस्य अयोध्यादिवस्य हरिश्चन्द्र चक्रवर्तिन उद्घोषः। यः कोऽपि ब्राह्मणः अरोगदृढगात्रं स्वपुत्रं महाराजाय ददाति चेत् तस्मै अनन्तकोटि विभूषितः श्री महाराजः आयुधं सुवर्णमुद्रिकाणि सहस्रधेनवः रमणीयं भवनं च प्रेच्छति। शृण्वन्तु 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 आर्याः। किमहम् अन्तः प्रवेष्टुं शक्नोमि? आगच्छतु भवान्, उपविशतु। अहं भवते कामपि सेवां कर्तुं शक्नोमि वा? मार्गेण गच्छन् आसन् ब्राह्मणदेवतायाः कुशलम् अन्वेष्टुं प्रविष्टः।
बालकानां कृते किञ्चित् खाद्यपदार्थान् अपि आनीतवान्। कृपया स्वीकरोतु। आगच्छन्तु आगच्छन्तु बालकाः, गृह्णन्तु गृह्णन्तु। धन्यवादः। भो ब्राह्मणश्रेष्ठ, अकालात् देशे सर्वत्र दुर्भिक्षः जातः। प्रजा अन्नपानेन विना अतीव क्लिष्टाः। भवान् अपि आपत्ग्रस्तः इति श्रुतवान्। आम्, क्लिष्टता प्रतिदिनम् अधिकतरा भवति। गृहस्थानां नित्यान्न उपार्जनम् एव अतीव दुःखेन अपि अशक्यम् इति प्राप्तम्। अहं किञ्चित् वक्तुम् इच्छामि। भवान् सावधानतया आकर्णयतु। कुलस्यार्थं प्रजां त्यजेत् इति प्रसिद्धं खलु। भवान् श्री हरिश्चन्द्रचक्रवर्तिनः उद्घोषं श्रुतवान् इति मन्ये। यदि एकं बालं महाराजाय ददाति चेत्। शान्ति शान्ति शान्ति, उद्विग्नता मास्तु। कृपया एकवारं चिन्तयतु। यदि इत्थं क्षामः चलति चेत् भवतः सर्वाः प्रजाः भवद्भ्यां सह पञ्चत्वं गमिष्यन्ति। यदि एकस्य पुत्रस्य त्यागः करिष्यति चेत् महाराजेन दत्तेन धनादिना सम्पूर्णं कुलं रक्षयितुं शक्तः भविष्यति भवान्। अहं ज्येष्ठपुत्रं न दातुं शक्नोमि। सः मम कुलदीपः। तेन अस्माकं पिण्डादिकं दातव्यं। कथं तं त्यक्ष्यामि? मम कनिष्ठं पुत्रं कदापि न दास्यामि। अहं सज्जोऽस्मि। महाराजस्य पार्श्वे अहं गमिष्यामि। मम प्रियभ्रातरं सुनश्चेपं न मुञ्जामि। मां स्वीकरोतु, भ्रातरं मुञ्जतु। शुनश्चेपयुक्तौ प्रतिहारी राजभटौ वनं प्रविशतः। अस्तु बालक, वयं यदिश्रमेण श्रान्ताः। किञ्चित् विश्रामं कृत्वा राजधानीं प्रति गच्छामः। तडागे आचमनं कृत्वा जलम् आनेष्यामः। तत्पर्यन्तम् अत्रैव तिष्ठः। अस्तु। दुर्भाग्यवान् अयं बालकः। अस्मिन् पृथिव्याम् अस्य दिनाः परिमिताः। हरिश्चन्द्रचक्रवर्तिनः महोदररोगं निवारयितुम् एनं सुन्दरं बालकं वरुणाय बलिं दास्यति। हा धिक्! कष्टं कष्टम्। अहं कस्मिन् जन्मनि कीदृशं पापमकरवम् येन इदं दुर्गतिम् आपन्नोऽस्मि। न कोऽपि मयि स्निह्यति। स्वजनदातारौ अपि कानिचन सुवर्णघण्टानां कृते विक्रीतवन्तौ। यदि पितरावपि न वाञ्छति चेत् को मां दुर्भगं वाञ्छति। अधुना जीविते कोऽपि अर्थः नास्ति। मरणेन अस्य शरीरस्य यस्य कस्यापि उपयोगः भवेत् चेत् का आपत्तिः। हे बालक, किमर्थं रोदिषि? को अस्ति भवान्? तव अभ्युदयकाङ्क्षी। वद, किम् अभवत्? मम पितरौ मां धनार्थं त्यक्तौ। हरिश्चन्द्र महाराजस्य रोगनिवारणार्थं क्रियमाणस्य वरुणयागस्य पशुरहं सम्भूतः। जीविते किमपि निश्चितं नास्ति। जीवितमेव महदाश्चर्यं, न मृत्युः। अभीः अभीः पुत्र, सर्वम् ईश्वरवशं खलु। यदा त्वं बलिमृगरूपेण यूपे बद्धः भविष्यति तदा मदनुग्रहेण एकः मन्त्रः तव मनसि उदेक्षति। तन्मन्त्रेण वरुणम् आराधयतु। ते त्वं दीर्घायुष्मान् करिष्यन्ति। आश्वस्तो भव वत्स। धन्योऽस्मि भगवन्। महापुरुषस्य दर्शनं दुर्लभो अगम्यो अमोघश्च। हरिश्चन्द्रस्य राजधानौ वरुणयागाय सज्जीकृता यागशाला। ॐ वरुणः शुक्लवर्णस्तु
द्विभुजपाशहस्तकः सर्वाभरणसंयुक्तः करण्डमुकुटान्वितः वीरवस्त्रधरः शान्तो महाबलसमन्वितः यज्ञसूत्रसमायुक्तो मकरासनसंस्थितः वाम वरुणाय जलाधिपतये पाशहस्ताय मकरवाहनाय पश्चिमाशापतये नमः। ओम महाबलाय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात्। सत्येन एनं बालकं बलिं दास्यति। अनेन बलिदानेन महाराजस्य स्वास्थ्यं भविष्यति किम्? अनुकम्प्यः बालः पिता एव एनं विक्रीतवान्। आयातु वरुणः शीघ्रं प्राणजीवनः अतुल्य बलवान् अत्र सर्वकामार्थसिद्धये। शुद्धस्फटिक संकाशं जलेशं व्यासदाम्पतिम् आवाह्वये प्रतीचीशं वरुणं सर्वकामदम्। इहागच्छ पशोः शरीरं सम्यक् पश्यतु। सपूर्णकाय खलु? पशुः परिशोधितः बलेः योग्यः। तदानीं पशोः सर्वद्वारबन्धनेन वरुणाय बलिं प्रयच्छतु। तदा अस्तु। ओम वरुणाय सांगाय सपरिवाराय सायुधाय सशक्तिकाय इदं नरबलिं समर्पयामि। भो वरुण दिशां रक्ष बलिं भुङ्क्ष्व सपरिवारस्य यजमानस्य अभ्युदयं कुरु गुरु। आयुकर्ता क्षेमकर्ता शान्तिकर्ता पुष्टिकर्ता तुष्टिकर्ता निर्विघ्नकर्ता वरदो भव। अनेन बलिदानेन वरुणः प्रीयताम्। ओम इमं मे वरुणस्तुति हवमन्या च मृडय त्वामवस्युराचके तत्त्वायामि ब्रह्मणा वन्दमानस्तदा सास्ते यजमानो हव्यभिः अहेडमानो वरुणेह बोध्युरुषतु समानायुः प्रमोषी यच्चिद्धिते विशोयताम् अदेव वरुणव्रतमनीमसिद्ध्यविद्यवि। हे ऋषि कुमार प्रसन्नो हे राजन तव नरबलिं स्वीकृतवान् त्वां रोगपाशेभ्यः मुञ्चामि। हे सुनश्चे त्वमद्य मन्त्रदृष्टा ऋषि यदिच्छसि धनं धान्यं पशुं शतसंवत्सरं दीर्घमाय किमपि पृच्छ सर्वं ददामि। भो भगवन् अनुगृहीतोऽस्मि, परन्तु मम हृदि एकः प्रश्नः अस्ति। अधुना को अस्ति मम पिता? जन्मदाता वा दरेण क्रियतः राजा वा जीवदाता भवान् वा? तात एतेषु न कोऽपि तव पिता पातीति पिता खलु। यस्य अनुग्रहेण तव मुखात् मन्त्रः निर्गतः स गुरु एव तव पिता, स एव तव हितैषी रक्षकः। महामहिमश्री ब्रह्मर्षि विश्वामित्रः प्रविशन्ति, सर्वे उत्तिष्ठन्तु। भो गुरुनाथ, भवता रक्षितोऽहम्। अहं तव पुत्रः, मां स्वीकरोतु। कृतज्ञताया च हृदि स्थिता मे वक्तुं न शक्या खलु यत्नतोऽपि। गुरो प्रसीद कृपया विधेहि त्वत्पादभक्तिं परमानुरक्तिम्।
शोभने पति देहि नः शक्तिं बुद्धिं तथा भक्तिं दर्शिते मार्गे चलनाय नित्यं यदि स्मरामस्तां त्वं न विस्मरः कालकासमये करुणाकर प्रभो हे प्रभो हे विभो हे गुरो हे गुरो हे गुरो भवन्तः जानन्ति एतत् कार्यं केन कृतं? तदैक्षत इति वेदवचन अनुसारेण पूज्य उपाचार्यपादाः एतस्य कार्यक्रमस्य सङ्कल्पः अकुर्वन्। तदनन्तरं तस्य ज्ञानमयं तपः इति अनुसारेण ते एव विस्तारम् अकरोत्। एतत् सर्वस्य फलं वयं सर्वे अपश्यत्। याभ्यां विना वयम् अमृतवाणी ज्ञातुं न शक्नुमः ताभ्याम् आचार्यौ नमो नमः। अथ पूज्य आचार्यपादं प्रति किञ्चित् अनुग्रहभाषणाय प्रार्थयामि। एतादृश अतीव सुन्दरः कार्यक्रमः वयं सर्वे दृष्टवन्तः। इदानीं भवन्तः सर्वे ज्ञातुं शक्नुवन्तः संस्कृतभाषा नैव क्लिष्टा, सत्यं खलु? अतीव सुन्दरमपि। एतदपि वयं ज्ञातुं शक्नुमः, गुरु अनुग्रहं विना, गुरुपदेशं विना, गुरोः साहाय्यं विना किमपि महत् कार्यं कर्तुं न शक्नुमः। किञ्चित् कर्तुं शक्नुमः, परन्तु महत् कार्यं चेत् गुरोः साहाय्यम् अवश्यम्। ते सर्वे वदन्ति, इदानीं सा ब्रह्मचारिणी अपि उक्तवती, एतत् सर्वम् अस्माकं गुरुवर्यः संवित् चैतन्यः तस्य उपकारं गणितुं न शक्यते। अत्र सभायाम् अहं वक्तुमिच्छामि, एते छात्राः सम्यक् पठन्ति, तस्य कारणं सः। यदि सः संस्कृतम् एतादृशं न पाठयति चेत् तादृशं वेदान्तपठनं न संभवति, न भवत्येव। एषः मम सौभाग्यम् एव इति मन्ये। यदा अहम् अत्र पाठयामि तत्समये सः अत्र अस्ति। एतत् गुरोः कटाक्षं मम प्रति वर्तते इति
प्रत्यक्षतया ज्ञातुम् अहं शक्नोमि। अद्य गुरुपूर्णिमा दिवसे सः गतवान् औषध महोदय। अद्य गुरुपूर्णिमा दिवसे व्यासजन्मतिथौ अस्माकं यत् भाषायां भगवान् वेदव्यासः रचितवान् भाषायामेव सम्पूर्णं कार्यक्रमः आसीत् इति मनसि आलोच्य अतीव मोदे। संस्कृतभाषा नैव क्लिष्टा, सुन्दरा, सुलभा, भवन्तः सर्वे पठितुं शक्नुवन्ति, अर्हन्त्यपि। किमर्थमिति चेत् वयं सर्वे भारतीयाः। यदि अस्माकं भाषां वयं न पठामश्चेत् के पठन्ति? चीनदेशीयाः पठन्ति, परन्तु ते पठन्ति, जपानीयाः पठन्ति, जर्मनीयाः पठन्ति। यदि तेषां समक्षं वयं संस्कृतं वदामश्चेत् अत्युत्तरम् अस्माकम् अवश्यं भवितव्यं, न चेत् अस्माकं शिरः तादृशं नीचः भविष्यति। तत् मा भूत्। महान् सन्तोषः, भवन्तः सर्वे शोभनं कार्यक्रमं दत्तवन्तः। धन्यवादाः। नाट्यं गन्धर्वाः, मानुषगन्धर्वाः, दैवगन्धर्वाः, सर्वे गन्धर्वाः अत्र आगतवन्तः। कार्यक्रमस्य ब्रह्मा अपि अत्र वर्तते। देवताः, नारदः, सर्वे सन्तोषः। यदि पूज्य गुरुजी अत्र अस्ति चेत् तस्य सन्तोषः अवश्यम् अतितराम् अभवत् इति मन्ये। एतत् रेकार्डिङ्ग् वर्तते खलु, अवश्यं दातुं शक्नुमः। ईश्वरानुग्रहेण सर्वं सम्पूर्णम् अभवत्। इदानीं शान्तिपाठः। सर्वे उत्तिष्ठन्तु। एकनिमिषः, भवान् किञ्चित् वदतु। अवश्यम् आगच्छतु। किमपि भवन्तः सर्वे अत्र आगत्य अस्य सभायाः शोभा वर्धिता। धन्यवादाः। यदा आचार्यवर्याः उक्तवन्तः तदा वयं सर्वे संस्कृतं पठितुं शक्नुमः। संस्कृतभाषायाः पठनं पाठनं एतदेव अस्माकं संस्कृतेः संरक्षणं करिष्यन्ति। भाषा एव संस्कृतेः चालकं भवति, मीडियं। चालकं विना संस्कृतिः अग्रतः न गच्छति। यदि भाषा नास्ति चेत् भाषायाः नाशेन तस्य संस्कृतेः अपि नाशः अवश्यं भविष्यति। अतः यदि अस्माकं पुरातनसंस्कृतिं रक्षयितुम् इच्छन्ति चेत् तदानीम् अवश्यं वयं सर्वे संस्कृतं सम्यक् पठित्वा संस्कृतद्वारा संस्कृतेः ज्ञानं प्राप्य स्वजीविते तस्य धर्मस्य स्थापनां कृत्वा कृतकृत्याः भवेयुः। धन्यवादाः। सर्वे उत्तिष्ठन्तु। मण्डितदशनरलसिता राजति भारत माता, नीतिबोधपरा मगीता बोधकयोगिनाख्या, रम्यसुरालय सन्धा क्रीड अम्लसुरलितजाङ्गा, अमितसिद्धा धन्या
शुभ फल बुद्धि सुमान्या जीयात् भारत शोभा अनुदिन मंगलदायक दयया भारत माता जयता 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 निज जन गण ममता भारत माता संस्कृति संस्कृतम बोलिए श्री सद्गुरुनाथ महाराज की जय। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। त्वमेव मयान्तकाले प्रभा त्वमेव विषादकाले सखा त्वमेव मयान्तकाले प्रभा त्वमेव भवा